नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः सान्द्रानन्दतनोहरे ननुपुरा देवासुरे सङ्करे तुत्कृत्त अभिकर्मशेषवशतो एतेन यादागति भूदल जन्मनाम् दिदिभुवाम् भारेण दूरादिदा भूमिप्रापविरिञ्चमाश्रितपदम् देवैपुरैवागदै दे। आहा दुर्जन भूरिभारमथिदाम् पाथो निधौ पादुगाम् एताम् पालय हन्दमे मे संवृद्ध देवानि मान् इत्यादिप्रचुरप्रलाभविभजा आलोक्यधामहे देवानां वदनानि वीक्ष्य परिदो यद्यो भवन्तं हरे पूजे चाम्बुजपूरमोन् अयिसुरा सत्यं सत्यम् धरित्या वज ननुनस्यापवदं जरक्षणविधौ दक्षो हि लक्ष्मीपदि सर्वे शर्बपुरःसरा वयमिदो ज्ञ वारिधिं नत्वादंस्तुमहे जवाल्ययोः ते मुग्धानिलशालि दुग्धजलधे स्थिरं यदा सङ्गदा यावत्कल्पदचिन्तनैगमनसस्तावल्सपाथो हृदये निशम्य सकलात् आनन्दयन्यो जीवान् आख्याद परमात्मना स्वयमहं वाक्यं तदा कर्ण्यता जाने दीनदशामहं दिविशदाम् भूमे च भीमै तच्छेवाय भवामि यादवकुले सोऽहम् समग्रात्मना देवावृष्णिकुले भवन्तु कलय देवाङ्गनाच्छावनो मत्स्येवार्थमिति त्वदीयवचनम् पाधो जभूरु श्रुत्वा